यदत्यन्तं तां यत्यलसगति वार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते। यत् अत्यन्तं, यदत्यन्तं बिकास् ऑफ संधि, ताम्यति अलसगति वार्तासु is a compound word. ताम्यत्यलसगति वार्तासु because of sandhi, api. ताम्यत्यलसगति वार्तास्वपि because of sandhi, शिवे tat etat becomes tadetat because of sandhi, कामाक्षि prakriti mridulam is a compound word, te prakriti mridulante because of sandhi, anuswara changes to nu there, padayugam is a compound word. यदत्यन्तं ताम्यत्यलसगति वार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगं किरीटैः विसर्ग changes to su there, सङ्घट्टं घास महाप्रणः, किरीटैः सङ्घट्टं because of sandhi, कथं धास महाप्रणः, सङ्घट्टं कथं because of sandhi, anuswara changes to ng there, iva kathamiva, सुरौघस्य is a compound word, घास महाप्रणः, सहते मुनीन्द्राणाम is a compound word, आस्ते मुनीन्द्राणामास्ते मनसि च कथं धास महाप्रणः, सूचिनिशिते is a compound word, किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते। यदत्यन्तं ताम्यत्यलसगति वार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलन्ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते। मनोरंगे मत्के विबुधजन सम्मोदजननी सरागव्यासंगं सरसमृदु संचार सुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणं रणन्मञ्जीरा ते चरणयुगली नर्तक वधूः। मनोरंगे is a compound word, matke विबुधजन सम्मोदजननी is a compound word, धास महाप्रणः, सरागव्यासंगम is a compound word, सरस मृदु संचार सुभगा, सरस मृदु संचार सुभगा is a compound word, भास महाप्रणः। मनोरंगे मत्के विबुधजन सम्मोदजननी सरागव्यासंगम सरसमृदु संचार सुभगा, मनोज्ञा is a compound word, कामाक्षि प्रकटयतु लास्य प्रकरणं is a compound word, रणन्मञ्जीरा is a compound word, ते चरणयुगली नर्तक वधूः is a compound word, धास महाप्रणः। मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणं रणन्मञ्जीराते चरणयुगली नर्तक वधूः। मनोरंगे मत्के विबुधजन सम्मोदजननी सरागव्यासंगं सरसमृदु संचार सुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणं रणन्मञ्जीराते चरणयुगली नर्तक वधूः।